ॐ श्रीकृष्णपरब्रह्मणे नमः अत अष्टादशोऽध्यायः मोक्षसंन्यासयोगः अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च हृषी केशा पृथक् काम्यानां कर्माणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागम् प्राहुस्त्यागं विचक्षणाः त्याज्यं दोष नदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषन्याग्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्मा नत्याज्यं कर्ममेव तत् दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्धनिच्छितं मतमुत्तमम् विनियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्यकुशलं कर्म कुशले नानुषजते त्यागी सत्त्वसमाविष्टो मेधाविन्नसंशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यगिनां प्रेत्या न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोधमे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च विविदाच्छ पृथक् चेष्टा दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्य न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि सैमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म, कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावशृणुतान्यपि ये सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्त्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विदान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धिराजसम् यत्तु कस्मिन् कार्ये सक्तमहैतुकम् अतत्वार्धवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफल प्रेप्सुना कर्म यत्तत्सात्विकमुच्छते, यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष सपौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोन्वहं नादि दृत्युत्साहसमन्वितः दु सिद्य सिद्ध्योकार कर्ता सात्क्य रागी कर्म फल प्रेपु लुब्ध हिंसात्म हर्ष हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः दीर्घसूत्री च कर्ता तामसमुच्यते बुद्धेर्भेदं धृतेच्छैव गुणतस्त्रिविदं शृणु प्रोचमानमशेषेण पृथक्त्वेन धनञ्जया निवृत्तिं च कार्याकार्ये भयाभये भन्दं मोक्षं च या बुद्धिस्सा पार्थसात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च प्रजानाति अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतान् च बुद्धिः सापार्दतामसि दृच्छायया धारयते प्राणेन्द्रियक्रियाः योगेना व्यभिचारिण्या धृतिः सा ययातु यया तु धर्मकामार्दान् दृत्या धारयतेऽर्जुना प्रसङ्गेन फलाकाङ्क्षी धृतिस्सापार्दराजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुचन विमुचन् विमुञ्चति धुर्मेधा धृतिः सा पार्दतामसि सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभा अभ्यासाद्रमते यत्र दुःखान्तां च निगच्छति यत्तदग्रे विषमिव परिणामेन्वृतोपमं तत् तत् सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रेनृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्दे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसद्मुदाहृतम् न तदस्ति पृथिव्यां वादिविदेवेषु न पुनः सत्वं प्रकृतिजैर्मुक्तं यदेव स्यात् त्रिभिर्गुणैः ओके okay.